हाँ सर। नमो नमः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। 15 श्लोकाः परिशीलिताः अस्माभिः। 15 श्लोके एतदुक्तमासीत्, भवान् यदि पुरतः तिष्ठति, अग्रे वल्मीकः अस्ति, वल्मीकाग्रे इंद्रधनुः किंचित दृश्यते। कथं तदा भवान् दृश्यते इति चेत्, भगवान् श्रीकृष्णः सः मयूरबर्हं धृतवान् अस्ति चेत् तस्य या शोभा भवति सा शोभा भवतः अपि दृश्यते इति वर्णनं कृतवान् अस्ति पूर्वतनश्लोके कविः। इदानीं ततः अग्रिमः श्लोकः अस्ति, 16 श्लोकः अस्ति। त्वय्यायत्तं कृषिफलमिति ध्रुविकारानभिज्ञैः प्रीतिस्निग्धैः जनपदवधूलोचनैः पीयमानः सद्यः क्षीरोत्कषणसुरभि क्षेत्रमारुह्यमालम् किंचित् पश्चात् व्रजलघुगतिर्भूय एवोत्तरेण इति श्लोकः। त्वयि आयत्तं कृषिफलम् इति भ्रूविकारानभिज्ञैः प्रीतिस्निग्धैः जनपदवधूलोचनैः पीयमानः सद्यः क्षीरोत्कषणसुरभि क्षेत्रम् आरुह्य मालम् किंचित् पश्चात् व्रज लघुगतिः भूयः एव उत्तरेण इति पदविभागः। यक्षः इदानीं मेघमुद्दिश्य वदन् अस्ति, ततः अग्रे गमनसमये भवान् मालं क्षेत्रं प्राप्नोति। मालं क्षेत्रं प्राप्नोति। मालशब्दस्य मालवा इति इदानीं यद्वदन्ति मध्यप्रदेशे, सः एव अर्थः इत्यपि केचन वदन्ति। प्रदेशविशेषः मालप्रदेशः, मालनामकं क्षेत्रं, मालवा क्षेत्रम् इत्येव अर्थः स्वीक्रियताम्। तत्र आरुह्य अनन्तरम् एवं वदति, तत्र विद्यमानाः जनपदवध्वः सन्ति। जनपदवध्वः, जनपद शब्दस्य वयम् एतेषु दिनेषु जिला डिस्ट्रिक्ट इत्यर्थे प्रयोगं तु कुर्वन्तः स्मः, किन्तु प्राचीने साहित्ये जनपद शब्दस्य तथा अर्थः नास्ति। तत्र जनपद शब्दस्य अर्थः ग्रामः, केषाञ्चित् ग्रामाणां समूहः, विशालः ग्रामः, तथा अर्थः वर्णितः अस्ति। नगरात् भिन्नमस्ति जनपदनामकम्। इदानीं जनपदे याः वध्वः निवसन्ति ताः वध्वः भवन्तम् अत्यन्तं प्रेम्णा पश्यन्ति। किमर्थं तथा प्रेम्णा पश्यन्ति इति चेत्, कृषिफलं त्वय्यायत्तं। कृषिकाः सर्वे मिलित्वा कृषिकार्यं कुर्वन्ति, किन्तु कृषिफलं सम्यक् सिद्धं भवति वा न वा इत्यत्र प्रमाणं किमिति चेत्, सम्यक् वृष्टिः भवति चेत् कृषिफलम् उत्तमं भविष्यति, धान्यसमृद्धिः भविष्यति। अतः कृषिकाणां धान्यसमृद्धिः
त्वदधीना अस्ति, त्वय्यायत्ता अस्ति, त्वदधीना अस्ति। कृषिफलं त्वदधीनं, त्वय्यायत्तम् अस्ति। तदर्थं भवान् अनुग्रहं करोतु इति तेषां जनानाम् इच्छा भवति। अतः कृषिफलं त्वय्यायत्तम् इति, कृषेः फलं त्वदधीनम् इति कृत्वा आगतं भवन्तम् अत्यन्तं प्रेम्णा पश्यन्ति ताः। सुन्दरम् एकं विशेषणं दत्तमस्ति, भ्रूविकारानभिज्ञैः प्रीतिस्निग्धैः जनपदवधूलोचनैः पीयमानः। जनपदवध्वः भवन्तं पश्यन्ति इति वाक्यस्य प्रयोगः कृतः नास्ति। जनपदवधूनां लोचनानि भवन्तं पिबन्ति। वस्तुतः वयं मुखेन पिबामः, लोचनानि कथं पिबन्ति इति प्रश्नः भवति। किन्तु जनपदवधूनां लोचनानि एव भवन्तं पिबन्ति। नेत्राभ्यां पानम् इति यः प्रयोगः अस्ति, एषः कालिदासस्य अत्यन्तं प्रियः प्रयोगः। मध्ये मध्ये सः तथा लिखति। रघुवंशमहाकाव्ये प्रथम सर्गे न द्वितीय सर्गे नन्दिन्याः सेवां यदा करोति दिलीपः, सः नन्दिनीं स्वीकृत्य वनान्तात् आश्रमं प्रति आगच्छति। तदा धेन्वाः पृष्ठतः आगच्छन्तं दिलीपमहाराजं तस्य पत्नी सुदक्षिणा पपौ निमेषालसपक्ष्मपङ्क्तिः उपोषिताभ्याम् इव लोचनाभ्याम् इति कालिदासः लिखति। सुदक्षिणा पतिं दिलीपं लोचनाभ्यामेव पपौ पीतवती। इत्युक्ते सस्पृहं पश्यति इति तात्पर्यम्। अत्यन्तं स्पृहया इच्छया पश्यति इति तात्पर्यम्। इदानीं वदति कविः, जनपदवध्वः याः सन्ति ताः भवन्तं प्रीतिस्निग्धैः लोचनैः पिबन्ति। अतः प्रीतिस्निग्धैः, प्रीत्या स्निग्धानि यानि लोचनानि सन्ति तादृशैः लोचनैः पीयमानः भवान् भवति। तेषां लोचनानाम् अन्यदेकं विशेषणमस्ति, भ्रूविकारानभिज्ञैः लोचनैः। एताः ग्रामेषु निवसन्त्यः याः सन्ति जनपदवध्वः, ताः भ्रूविकारं न जानन्ति। नगरे याः निवसन्ति ताः एतादृशीः विद्याः जानन्ति, किन्तु ग्रामे याः निवसन्ति अत्यन्तं मुग्धाः, ताः जनपदवध्वः तासां प्रीतिस्निग्धैः जनपदवधूलोचनैः पीयमानः भूत्वा भवान्, तादृशलोचनैः दृश्यमानः भवान् ततः अग्रे मालम् इति क्षेत्रम् अस्ति। मालवा प्रदेशस्य क्षेत्रम् इति चिन्तयामः। तद् क्षेत्रम् इदानीं कथमस्ति इति चेत्, सद्यः क्षीरोत्कषणसुरभि, सद्यः इदमिदानीं क्षीरेण तत्र उत्कषणं कृतमस्ति। क्षीरं नाम हलम्, इदमिदानीं हलं स्वीकृत्य तत्र कषणं नाम कर्षणं कृतमस्ति। इदमिदानीं हलेन तत्र कर्षणं कृतमस्ति। यदा इदमिदानीं हलेन कर्षणं कृतमस्ति तत्र जलं पतति चेत् अत्यन्तं सुगन्धः ततः आगच्छति, मृद्गन्धः, भूम्याः गन्धः आगच्छति। तादृशगन्धसहितं
सद्यस्वीरोत्कषण सुरभि मालं क्षेत्रम् अस्ति तादृशं क्षेत्रम् आरुह्य नाम तदुपरि गत्वा इति तात्पर्यम्। मालवा क्षेत्रं यदस्ति तदुपरि गत्वा न केवलं गत्वा अन्यम् अर्थं व्याख्याने लिखन्ति तत्र वर्षणमपि कृत्वा मालं क्षेत्रम् आरुह्य तत्र वर्षणमपि कृत्वा अनन्तरं किञ्चित् पश्चात् व्रज किञ्चिदेव ततः पश्चात् व्रज गच्छ कथम् उत्तरेण व्रज भूयः पुनरपि उत्तरेण व्रज इत्युक्ते तद् क्षेत्रं गत्वा तत्र किञ्चिदिव वर्षणं कृत्वा पश्चात् पुनः अपि उत्तरेण नाम उत्तरदिशा अग्रे गच्छतु इति वदन् अस्ति। ग्रामविषये कालिदासस्य कीदृशं ज्ञानमस्ति ग्रामीणाः वध्वः ग्रामवनिताः कथं भवन्ति तस्य चिन्तनं सर्वमपि अत्र ज्ञातुं शक्यते। तर्हि त्वय्यायत्तं कृषिफलम् इति भ्रूविकारानभिज्ञैः प्रीतिस्निग्धैः जनपदवधूलोचनैः पीयमानः त्वम् अनन्तरं सद्यस्वीरोत्कषण सुरभि मालं क्षेत्रम् आरुह्य किंचित् पश्चात् भूयः लघुगतिः उत्तरेण व्रज। लघुगतिः इति शब्दस्य अहम् अर्थं न उक्तवान्। तदनन्तरं भवान् लघुगतिः क्षिप्रगतिः भूत्वा अग्रे गच्छतु। तन्नाम तत्र किञ्चिदिव वर्षणं करोतु इत्युक्तवान्। वर्षणं करोति चेत् उदरे यः भारः आसीत् जलरूपः भारः सः भारः किञ्चित् अवतारितः भवति लगेज न्यूनं भवति तदनन्तरं वेगेन गन्तुं शक्नोति। अतः लघुगतिः भूत्वा पुनरपि उत्तरेण व्रज गच्छ इति एतस्य श्लोकस्य अर्थः। अग्रे गच्छामः। अग्रिमः श्लोकः 17 अस्ति। त्वामासार 17 त्वामासार प्रशमितवनोपप्लवं साधुमूर्ध्ना वक्ष्यत्यध्वश्रमपरिगतं सानुमानाम्रकूटः दक्षुद्रोऽपि प्रथमसुकृतापेक्षया संश्रयाय प्राप्ते मित्रे भवति विमुखः किं पुनर्यस्तथोच्चैः इति श्लोकः। त्वाम् आसार प्रशमित वनोपप्लवं साधु मूर्ध्ना वक्ष्यति अध्वश्रम परिगतं सानुमान् आम्रकूटः न क्षुद्रः अपि प्रथम सुकृतापेक्षया संश्रयाय प्राप्ते मित्रे भवति विमुखः किं पुनः यः तथा उच्चैः इति पदविभागः। मालप्रदेशात् अनन्तरं कुत्र गच्छति भवान् इति चेत् अग्रे कश्चन सानुमान् अस्ति। सानुमान् सानुः अस्य अस्ति इति सानुमान् नाम पर्वतः। तस्य पर्वतस्य नाम किमिति चेत् आम्रकूटः। यथा चित्रकूटः अस्ति तथा अग्रे आम्रकूटः नाम कश्चन पर्वतः अस्ति। आम्रकूटः नाम सानुमान् अस्ति। तस्य पर्वतस्य समीपगमनात् पूर्वमेव भवान् किं कृतवान् भवति इति चेत् त्वामासार प्रशमितवनोपप्लवम् वने कुत्रचित् उपप्लवः उत्पन्नः भवति। उपप्लवः नाम दावाग्निः। तस्मिन् प्रदेशे यत्र आम्रकूट पर्वतः अस्ति तस्य पर्वतस्य कस्मिंश्चित् भागे दावाग्निः उत्पन्नः भवति। पश्यति भवान् दृष्ट्वा भवान् किं करोति इति चेत्
तदुपरि आसारं पातयति। आसारं नाम धारासम्पात आसारः इति अमरकोश। धारासम्पात आसारः इत्युक्ते धाराकारेण वृष्टिपतनम् आसारः इति कथ्यते। इत्युक्ते आम्रकूटस्य कस्मिंश्चित् भागे अरण्याग्निं भवान् पश्यति चेत् भवान् किं करोति इति चेत् धाराकारेण वृष्टिं श्रावयति। तदा किं भवति इति चेत् वनोपप्लवः, वनाग्निः यः अस्ति सः प्रशमितः भवति। भवान् तस्य प्रशमनं कृतवान् भवति। अतः भवान् एकं महान्तम् उपकारं कृतवान् भवति। कीदृशम् उपकारम् इति चेत् आम्रकूटे कुत्रचित् दावाग्निः दृष्टः, तं भवान् धाराकार वृष्ट्या प्रशमितवान् अस्ति। तादृशं भवन्तम् आसार प्रशमित वनोपप्लवं भवन्तं सः आम्रकूटः किं करोति इति चेत् मूर्ध्ना वक्ष्यति। सः सम्यक् भवन्तं किं करोति इति चेत् मूर्ध्ना वक्ष्यति, शिरसा सह वहति। वहति इत्यस्यैव लृट्लकारे वक्ष्यति इति रूपम्। वक्ति वच परिभाषणे धातोरपि वक्ति इत्यस्यापि लृट्लकारे वक्ष्यति इत्येव रूपम्। वहति वह प्रापणे धातोरपि लृट्लकारे वक्ष्यति इत्येव रूपम्। अतः सः आम्रकूटपर्वतः भवन्तं शिरसा वक्ष्यति। किमर्थम् इति चेत् कारणद्वयम्। एकं किमिति चेत् सः इदमिदानीं भवान् तत्र यः अरण्याग्निः दृष्टः तस्य प्रशमनं कारितवान् अस्ति स्वीयेन आसारेण। द्वितीयमस्ति भवान् अध्वश्रमपरिगतः। अध्वश्रमः मार्गे गमनेन श्रमः भवति, मार्गायासः भवति। मार्गायासेन भवान् पीडितः अस्ति। अध्वश्रमपरिगतं भवन्तम् आसार प्रशमित वनोपप्लवं भवन्तं सः आम्रकूटः साधु सम्यक् मूर्ध्ना वक्ष्यसि, मूर्ध्ना वक्ष्यति, स्वस्य शिरसा सह धरिष्यति भवन्तम्। चिन्ता करणीया नास्ति। आम्रकूटः स्वागतं कृत्वा भवन्तं शिरसा वक्ष्यति। अनन्तरं कालिदासः वदति न क्षुद्रोऽपि प्रथमसुकृतापेक्षया संश्रयाय प्राप्ते मित्रे भवति विमुखः किं पुनर्यस्तथोच्चैः। लोके कथमस्ति इति चेत् कश्चन जनः क्षुद्रः अस्ति, न तावान् उत्तमः, अत्यन्तं संस्कृतः न, क्षुद्रः जनः अस्ति। तादृशः जनः अपि स्वाश्रयाय, स्वस्य संश्रयाय, स्वस्य आश्रयाय यदि मित्रं प्राप्तं भवति, मित्रम् आगतं भवति। कीदृशं मित्रम् इति चेत् प्रथमसुकृतापेक्षया पूर्वं कृतम् उपकारं गृहीत्वा कश्चन आगच्छति। अहं पूर्वं कञ्चन उपकारं कृतवान् अस्मि इत्यादि चिन्तयन् कश्चन आगच्छति। अतः प्रथमसुकृतापेक्षया संश्रयाय मित्रे प्राप्ते सति क्षुद्रः अपि जनः तस्य विषये विमुखः न भवति। सः अतीव क्षुद्रः जनः एव चेदपि पूर्वं सः मह्यम् उपकारं कृतवान् आसीत् इति इदानीमपि तं प्रीत्या स्वागतीकरोति एव। एवं सति किं पुनः तथा उच्चैः, यः उच्चैः अस्ति, उच्चैः नाम उन्नतः इत्येक आकारेणापि तथैव स्वभावेनापि उन्नतः सत्पुरुषः अस्ति। सत्पुरुषाणां विषये पुनः किं वक्तव्यम्। अतः अन्तिम पंक्तिद्वयं यदस्ति तस्य अर्थं पुनः कथयामि। क्षुद्रः जनः अस्ति चेदपि सः अपि स्वस्य आश्रयं प्रति यः आगच्छति, किन्निमित्तम् आगच्छति? प्रथमसुकृतापेक्षया, प्रथमं सुकृतं यत् कृतमस्ति तद् स्मरन् अपेक्षया यदा आगच्छति तदा
तस्य मित्रस्य विषये क्षुद्रः जनः अपि विमुखः न भवति, सुमुखः एव भवति। एवं सति तथा उच्चैः विद्यमानः जनः, आम्रकूटसदृशः उच्चैः विद्यमानः जनः पुनः किं कुर्यात्? स्वागतं कुर्यात् एव। अत्रापि अर्थान्तरन्यासालङ्कारः एव। पुनः वदामि, आसार प्रशमित वनोपप्लवम् अध्वश्रम परिगतं त्वाम् आम्रकूटः नाम सानुमान्, सानुमान् आम्रकूटः मूर्ध्ना शिरसा साधु वक्ष्यति, सम्यक् वहनं करिष्यति। किमर्थम् इति चेत् प्रथम सुकृतापेक्षया संश्रयाय मित्रे प्राप्ते सति क्षुद्रः अपि विमुखः न भवति, क्षुद्रः अपि विमुखः न भवति। किं पुनः? यथा तथा उच्चैः, तथा उच्चैः विद्यमानः जनः पुनः किं कुर्यात् इति अस्य अन्वयः। अग्रिमः श्लोकः 18 श्लोकः। मध्ये एकः श्लोकः त्यक्तः अस्ति। मया पूर्वमेव उक्तमासीत् केचन श्लोकाः त्यज्यन्ते इति। अग्रिमः 19 श्लोकः अस्ति। स्थित्वा तस्मिन् वनचरवधू भुक्तकुञ्जे मुहूर्तम् तोयोत्सर्गद्रुततरगतिः तत्परं वर्त्मतीर्णः रेवां द्रक्ष्यसि उपलविषमे विन्ध्यपादे विशीर्णां भक्तिच्छेदैरिव विरचितां भूतिमङ्गे गजस्य। स्थित्वा तस्मिन् वनचरवधू भुक्तकुञ्जे मुहूर्तम् तोयोत्सर्गद्रुततरगतिः तत्परं वर्त्म तीर्णः रेवां द्रक्ष्यसि उपलविषमे विन्ध्यपादे विशीर्णां भक्तिच्छेदैः इव विरचितां भूतिम् अंगे गजस्य इति पदविभागः। पूर्वतन श्लोके उक्तमस्ति आम्रकूटः नाम सानुमान् अस्ति। सानुमान् पर्वतः। सः पर्वतः भवन्तं किं करोति इति चेत् अत्यन्तं प्रेम्णा शिरसा वक्ष्यति इति उक्तवान् अस्ति। सः शिरसा ऊढवान् आनन्देन अत्रैव तिष्ठामि इति मा चिन्तयतु। अतः वदन् अस्ति स्थित्वा तस्मिन् कियत् कालपर्यन्तम् इति चेत् मुहूर्तं स्थित्वा, दीर्घकालं तत्र मा तिष्ठतु। अध्वश्रम परिगतः अस्ति भवान्, मार्गायास पीडितः अस्ति, तदर्थं कश्चन विश्रामः स्वीकरणीयः चेत् मुहूर्तं यावत् तिष्ठतु। कुत्र इति चेत् सानुमति आम्रकूटे। स च आम्रकूटः कीदृशः अस्ति इति चेत् वनचरवधू भुक्तकुञ्जे आम्रकूटे। वनचरवध्वः, वने ये चरन्ति, वने चराः व्याधाः वनवासिनः तादृशाः। वनचराणां वध्वः तत्रत्य पर्वतस्य कुञ्जेषु उपविश्य भुक्तवत्यः भवन्ति, भोजनमपि कृतवत्यः भवन्ति, कदाचित् भोगादिकमपि अनुभूतवत्यः भवन्ति। अतः वनचरवधू भुक्तकुञ्जः सानुमान् आम्रकूटः। तस्मिन् आम्रकूटे वनचरवधू भुक्तकुञ्जे सानुमति आम्रकूटे मुहूर्तं स्थित्वा, मुहूर्तकालपर्यन्तं केवलं स्थित्वा अनन्तरं
द्रुततर गतिः तत्परं वर्त्म तीर्णः। भवतः इदानीं वेगम् अधिकं करोति भवान्, करणीयम् इति तात्पर्यम्। कथं वेगम् अधिकं करोति इति चेत् तोयोत्सर्गद्रुततर गतिः, तोयस्य उत्सर्गं कृतवान् अस्ति। जलं यद् सङ्गृहीतमासीत् तस्य जलस्य इदानीं श्रावणम् उत्सर्गं त्यागं कृतवान् अस्ति। पूर्वमेव उक्तमस्ति कुत्रचित् वनाग्निः आसीत्, वनाग्नेः प्रशमनाय एषः जलस्य स्रावं कृतवान् अस्ति। तस्मात् कारणात् तोयोत्सर्गं कृतवान् अस्ति, अतः भारः न्यूनः अस्ति, वेगेन गन्तुं शक्नोति। अतः इदानीं मेघः अस्ति तोयोत्सर्गद्रुततर गतिः, जलस्य परित्यागेन प्राप्तवेगः अस्ति। तादृशः तोयोत्सर्गद्रुततर गतिः भूत्वा भवान् तत्परं तदनन्तरं तत्परं यः वर्त्म अस्ति, यत् वर्त्म वर्त्म नाम मार्गः, तदनन्तरं यः मार्गः अस्ति तं मार्गं तीर्णः सन् अतिक्रान्तः सन् वर्त्म तीर्णः सन् तस्य मार्गस्य क्रमणं कृतवान् भूत्वा भवान् अनन्तरम् अग्रे गच्छति चेत् रेवां द्रक्ष्यसि। ततः अग्रे गच्छति चेत् तत्र रेवा दृश्यते। रेवा नाम नर्मदा नदी, नर्मदायाः अन्यत् नाम रेवा। तदनन्तरं रेवां द्रक्ष्यसि त्वं। कुत्र रेवां द्रक्ष्यसि इति चेत् विन्ध्यपादे, विन्ध्यपर्वतस्य आरम्भः भवति तत्र। विन्ध्यपर्वतस्य आरम्भे पर्वतस्य पादभागे विन्ध्यपादे सा रेवा नदी विशीर्णा अस्ति, स्रस्ता अस्ति, दीर्घं सञ्चरन्ती अस्ति। विन्ध्यपादे विशीर्णा अस्ति। कीदृशे विन्ध्यपादे इति चेत् उपलविषमे, तत्र उपलाः सन्ति, पाषाणाः सन्ति, महामहापाषाणाः सन्ति। पाषाणानां कारणतः विन्ध्यपादः यः अस्ति, विन्ध्यपादः समः नास्ति, विषमः अस्ति। विन्ध्यपादः विषमः अस्ति। तस्मिन् विषमे विन्ध्यपादे रेवा नदी विशीर्णा स्रस्ता अस्ति। तां रेवां भवान् द्रक्ष्यति। कथं दृश्यते सा रेवा इति चेत् अत्र एकं विशेषणं ददाति। सा गजस्य अंगे भक्तिच्छेदैः इव विरचितां भूतिम् इति अत्र वर्णनं कृतमस्ति। कश्चन विशेषः अस्ति। गजः अस्ति, गजस्य शरीरे शृंगारनिमित्तम् अलङ्कारनिमित्तं विविधानि चित्राणि लिखन्ति। तत्र एकमस्ति भक्तिच्छेदाः इति कुर्वन्ति। भक्तिच्छेदाः तस्य शब्दस्य अर्थः अस्ति भक्तिशब्दस्य रचनाः, भिन्न भिन्न चित्ररचनाः। भक्तिः तस्य छेदाः नाम प्रकाराः, रचना प्रकाराः, भिन्न भिन्न चित्रलेखन प्रकाराः सन्ति। तैः रचितां भूतिमिव, भूतिः नाम भस्म इति एकः अर्थः, अन्यः अर्थः भूतिशब्दस्य शृङ्गारः अलङ्कारः इत्युक्ते गजस्य महत् शरीरमस्ति। तादृशे शरीरे प्रायशः पादभागे किञ्चित् अलङ्काररूपं किञ्चित् रेखा, भिन्न भिन्न रेखाः लिखिताः सन्ति। रेखाणां रचना यथा दृश्यते तद्वत् विन्ध्यपर्वतस्य पादे एषा रेवा दृश्यते। तां रेवां भवान् तत्र गत्वा द्रक्ष्यति। अतः इदानीम् अन्वयं पुनः वदामः। तस्मिन् वनचरवधूभुक्तकुञ्जे आम्रकूटे, यस्मिन् आम्रकूटे वनचरवध्वः भोगादिकम् अनुभूतवत्यः, भोजनं वा कृतवत्यः,
तादृशे आम्रकूटे मुहूर्तं स्थित्वा दीर्घकालं मा तिष्ठतु। दीर्घकालं तिष्ठति चेत् अस्य विलम्बः भवति। अतः मुहूर्तं स्थित्वा अनन्तरं तोयोत्सर्गद्रुततरगतिः भवान्। जलस्य परित्यागेन प्राप्तवेगः भवान्। तत्परं यत् वर्त्मा अस्ति तदनन्तरं यः मार्गः अस्ति तं मार्गं तीर्णः सन् अतिक्रान्तः सन् अग्रे गत्वा विन्ध्यपादे, कीदृशे विन्ध्यपादे, उपलविषमे विन्ध्यपादे विशीर्णां रेवां द्रक्ष्यति। विन्ध्यपादे रेवा कथं विशीर्णा अस्ति इति चेत् उपमा दर्शिता अस्ति। गजस्य अंगे भक्तिच्छेदैः विरचिता भूतिः इव अस्ति। तादृशी रेवां द्रक्ष्यति इति अस्य अन्वयः। अग्रिमः श्लोकः। समयः अस्ति वा? अस्ति। 4 निमिषं किञ्चित् वेगेन निमिषत्रयम् अस्ति। निमिषत्रयमेव अस्ति। तर्हि अग्रिम सत्रे एव कुर्मः। निमेषद्वयमेव अस्ति चेत् अस्तु नाम निमेषद्वयमेव अस्ति इति कारणतः अत्रैव उपसंहारं करोमि। केऽपि प्रश्नाः सन्ति चेत् एकनिमेषः अस्ति प्रष्टुं शक्यते। निमिषत्रयम् अस्ति। रेकार्डिंग परिहर्तुं शक्यते महोदय। कोऽपि प्रश्नः अस्ति चेत्